नारायणाखिल गुरु भगवन् नमस्ते सर्वत्र गोविंद नाम संकीर्तनम् गोविंदा गोविंदा त्वद्वपुन्नवकलाय कोमलम् प्रेमदोहनमशेषमोहनम् ब्रह्मतत्त्वपरचिन्मुदात्मकम् वीक्षसम्मुहुरन्वहं स्त्रियः मन्मथोन्मथितमानसाक्रमात् तद्विलोकनरतास्ततस्ततः गोपिकास्तवनसे हिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टयः त्वद्गतेन मनसा मृगेक्षणाः वेणुनादमुपकर्ण्य दूरतः तद्विलासकथयाभिरेमिरे काननान्तमितवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्यया कलितपादमास्थितः प्रत्यपूरयत वेणुनालिका मारबाणधुतखेचरीकुलम् निर्विकार पशुपक्षिमण्डलम् द्रावणं च दृशदामपि प्रभो तावकं व्यजनि वेणुकूजितम् वेणुरन्धतरलाङ्गुलीदलम् तालसञ्चलितपादपल्लवम् तस्थितं तव परोक्षमप्यहो संविचिन्त्य मुहुरं व्रजाङ्गनाः निर्विशङ्क भवदङ्गदर्शिनीः खेचरी खगमृगान् पशूनपि त्वत्पदप्रणयिकाननं च ताः धन्यधन्यमिति नन्वमानयन् आपिबेयमधरामृतं कदा वेणुभोक्तरसशेषमेकदा दूरतो भतकृतं दुराशयेति आकुला मुहुरिमा समामुहन् प्रत्यहं च पुनरित्थमङ्गनाः चित्तयोनिजनितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्य मूढताम् रागस्तावज्जायते हि स्वभावात् मोक्षोपायो यत्न तस्यान्न वा स्यात् तासां त्वेकं तद्वयं लब्धमासीत् भाग्यं भाग्यं पाहि मां मारुतेश नारायणाखिल गुरु भगवन् नमस्ते सर्वत्र गोविंद नाम संकीर्तनम् गोविंदा गोविंदा।